सूक्तिमालायां लोकवशीकरणार्थं क्षमा स्नेह दयादीनां प्राधान्यं प्रदर्शयति। क्षमया दयया प्रेम्णा सून्द्रतेनार्जवेन च वशीकुर्याज्जगत्सर्वं विनयेन च सेवया। पदच्छेदः सून्द्रतेनार्जवेन सून्द्रतेन अधिकम् आर्जवेन वशीकुर्याज्जगत् वशीकुर्यात् अधिकं जगत्। अन्वयः अर्थः क्षमया क्षमागुणेन दयया कारुण्येन प्रेम्णा स्नेहेन सून्द्रतेन सत्यवचनेन आर्जवेन च वात्सल्येन च विनयेन विनीतभावेन सेवया च सेवनप्रवृत्त्या च सर्वं जगत् अखिलं लोकं वशीकुर्यात् स्वायत्तीकुर्यात्। सारांशः क्षमया दयया सत्यवचनेन स्नेहेन विनयेन सेवनेन च सर्वं लोकं वशीकर्तुं शक्नुमः। लोकहितार्थं क्षमादयः गुणाः आचरणीयाः इति तात्पर्यम्।